अस्तु, इतः पर्यन्तम् अस्माकं कृते व्याकरणविषये किं किम् अभवत् इति किञ्चित् पठेम। किम् अभवत् इत्युक्ते अत्र शत्रन्तपदं तकारान्त नपुंसकलिङ्गम् अस्ति चेत् अत्र पठत् इति भवति। पठत् इति नपुंसकलिङ्गे प्रथमविभक्ति अपि अस्ति, अनन्तरम् एतत् प्रातिपदिकमपि अस्ति। नपुंसकलिङ्गे पठन्, पठन्तौ, पठन्तः इति भवति। इदानीं एतत् पठन् इति भवति, नपुंसकलिङ्गे पठत् इति भवति। अत्र प्रथमविभक्ति द्वितीयविभक्ति एव अत्र परिवर्तनं भवति। तृतीय आरभ्य नपुंसकलिङ्गे अनन्तरं पुल्लिङ्गे किमपि परिवर्तनं नास्ति, समानपदमेव। वयम् एतत् विषये जानीमः एव। अनन्तरम् अत्र किमस्ति, सप्तमी विभक्ति एकवचनं चेत् अत्र पठति इति भवति। पठन् पठति एव, परन्तु अत्र तदेव अत्र भवति पठति इति, परन्तु अत्र पठन्ति, पठन्त्यौ, पठन्त्यः इति भवति। कुत्र पठन्त्यः, पठन्त्यौ, पठन्त्यः इति स्त्रीलिङ्गे भवति। इदानीम् अत्र पठन्ति इति दीर्घं भवति। स्त्रीलिङ्गे प्रथमविभक्ति एकवचनं पठन्ति एव, परन्तु अत्र नपुंसकलिङ्गे पठन्ति इति दीर्घ ईकारः श्रूयते। अनन्तरं बहुवचने ह्रस्वमेव श्रूयते नपुंसकलिङ्गे। अत्र किञ्चित् मनसि स्थापनीयमेव, कुत्र कुत्र अत्र परिवर्तनं भवति इति। अनन्तरं गच्छन्ति इति अस्ति। गच्छन्ति लिखन्ति यत्र भवति तत् स्थाने अत्र अन्यपदं प्रयोगं कुर्मः चेत्, बालकाः विद्यालयं गच्छन्ति, एतत् बालकाः, अतः तत्र गच्छन्ति इति धातु भवति, गम् गम्लूरु धातोः अत्र प्रयोगं कुर्मः चेत् गच्छन्ति इति भवति। गच्छन्ति यानानि मया दृश्यन्ते, शत्रान्तपदं गच्छन्ति यानानि। गच्छन्ति इति अत्र नपुंसकलिङ्गं बहुवचने अस्ति, नपुंसकलिङ्गम् अस्ति, अतः एव अत्र यानानि इति वयं द्रष्टुं शक्यते। बालिका गच्छन्ति अस्ति, गच्छन्ति एकवचनमेव, किम् अत्र बालिका अपि एकवचनम्, अतः तत्र प्रथमविभक्ति एकवचनं गच्छन्ति इति भवति। इदानीम् अत्र पदसङ्ग्रहः अस्ति। पदसङ्ग्रहः गण इति धातुः स्वीकुर्मः चेत् कौण्ट्, गण इति कौण्ट् इति अस्ति। अत्र लट्लकारे गणयति, गण्यते कर्मणि, अनन्तरं गणयिष्यति। स्यतासि लृ लुटोः इति सूत्रेण इस्य इति आगच्छति। एतत् आर्धधातुकम् अस्ति, आर्धधातुकप्रत्ययम् अस्ति। आर्धधातुकं शेषः इति सूत्रेण आगत्य कार्यं करोति। गणयितव्यं, तव्यत् प्रत्ययं, गणनीयम्, अनन्तरं गणितः, गणिता, गणितं। गणितः पुल्लिङ्गं, गणिता स्त्रीलिङ्गं, गणितं नपुंसकलिङ्गम्। एतत् सर्वाणि पदानि कुत्र द्रष्टव्यं चेत्, अन्यपदम् एतत् विषये किम् अस्ति चेत् कृत् एव अन्ते अस्ति, सफिक्स् कृत् एव अन्ते अस्ति चेत् एतत् कृदन्तम् इति अत्र वक्तुं शक्यते। अनन्तरम् अत्र पुल्लिङ्गे किं भवति, स्त्रीलिङ्गे किं भवति इति तत्र दत्तं। सुशीला भगिनी एव पठतु। गणितवान्, गणितवती, गणितवान्, गणितवती, तवतु। गणयन्, गणयन्ति, शत्रु। गण्यमानः, शानच्। गणयित्वा, त्वान्तम्।
विगणय्य लेबन्तं गणयितुं तुमुन् अग्रे पठामि वा महोदय अत्र क्लेशः अस्ति वा न अस्ति इदानीम् अत्र चर् इति अस्ति एतत् पदं स्वीकृत्य किं किं भवति इति अत्र वीणा भगिनी पठतु संशयः अस्ति चेत् पृच्छतु इदानीम् अत्र अग्रे पठतु Char is to graze, to eat, or to roam. Charati, latlakara. Charyate is atmanepadi. Charishyati, lit lakara. Charita आत्मनेपदी कर्मणि अस्ति अत्र कर्मणि karmani. Charyate is karmani. Charitavyam is tavyat. Charaniyam is aniyar. Charitaha, charita, charitam is itta pratyaya. Pullinga, Strilinga, Napumsakalinga. Charitavan is Tvantam Pratyaya. Charitavati is Strilinga. Charan, Charanti, Shatru Pratyaya. Pullinga, Strilinga. Charitva is Tva Pratyaya. Pracharya, Labantam. Charitum is Tumun. अत्र प्रचर्य इति अस्ति खलु हा अत्र उपदा दीर्घः अस्ति चेत् किं भवति प्रचार्य प्रचार्य इति भवति प्रचार्य प्रचार्य अस्तु इदानीम् अत्र इक्तवत् इति उक्तवती खलु इक्तप्रत्ययम् इक्तप्रत्ययम् अत्र मया पूर्वम् उक्तम् अत्र ता एव तिष्ठति ककारः इत् भवति केन सूत्रेण उत्तमं ला अस्ति श अस्ति कु कुचुटु तुप्पु कु इति पञ्चवर्णाः सन्ति अतः लट्युपततिते इत्यनेन एव ककारः लोपः भवति अत्र किं तिष्ठति अन्ते ता एव तिष्ठति अतः तत्र इक्तप्रत्ययम् इति न वक्तव्यम् मनसि स्थापयतु कोऽपि उक्तवन्तः चेत् इक्तप्रत्ययम् इति उक्तवन्तः चेत् न इक्तप्रत्ययं ककारः लोपः भवति अत्र एकं सूत्रम् अस्ति रशकतत् इति एतत् तदेव अत्र पाठनीयम् इदानीं पठितवन्तः अनन्तरं कोऽपि किमपि न ज्ञातवन्तः चेत् तेषां कृते एतत् वक्तव्यमेव अस्तु अग्रे इदानीं चिञ्ज् इति अस्ति चिञ्चति इति सुशीला भगिनी पठतु चिनोति चीयते चेष्यति लट् लकार कर्मणि प्रयोग and लृट् लकार चेतव्यं चयनीयं तव्यत् अनीयत् चितः चिता चितं प्रत्यय पुल्लिंग स्त्रीलिंग नपुंसकलिंग चितवान चितवती तवतु प्रत्यय चिन्वन् चिन्वन्ति शत्रु प्रत्यय चित्वा त्वान्तं विचित्य लेबन्धं चेतुं तुमुन् अस्तु अत्र किमपि अत्र छी एव अस्ति खलु छी एव अस्ति अनन्तरम् अत्र चेष्यति इति भवति चेष्यति इति भवति अनन्तरं चीयते इति भवति किमर्थम् अत्र चीयते इति भवति इति प्रश्नः उदेति बहवः कार्याणि सन्ति परन्तु भवन्तः कृते अत्र किं सूत्राणि द्रष्टव्यमेव इच्छति वा हाँ महोदय सूत्राणि द्रष्टव्यं चेदेव मनसि एतत् आगच्छति न तु अत्र चयति चीयते अत्र विद्युत् गतं वा सुशीला भगिनी
Susila Bhagini? Sushila Bhagini, I think her video is stopped. Gone. Current has gone, I think. I think so. चीयते इति अस्ति। सुशीला भगिनी श्रोतुं शक्यते वा? Don't know, maybe it is disconnected, Mahodaya. Shall I read the next one, Chiti? न, अत्र चीयते इति Okay. द्रष्टुं शक्यते वा? चित्रं चित्रं स्वीकरोतु। Okay. एकनिमिषम्। अत्र शेर् करणीयं खलु? मया कृतम्, अत्र शेर् कृतं, पश्यतु। द्रष्टुं शक्यते खलु? अत्र चीयते इति अस्ति। चिञ्ज एव धातु, पठतु। चीयते, चीयेते। अत्र चिञ्ज इति अस्ति खलु? अत्र किमपि सिञ्ज इति रस्वं भवति खलु? इदानीम् अत्र ची इति अस्ति। चीयते। एतत् केन सूत्रेण दीर्घः भवति इति पठितुम्। इदानीं पठतु, आरम्भतः पठतु। चयने चिङ् भूवादयो धातवः ची अधिकं लट् वर्तमाने लट् ची अधिकं ल भावकर्मणोः ची अधिकं त तिप्तस्ति तिप्तश्चिङ् सिप्तस्थि मिब्वस्मत् मिब्वस्मस् तथा तथा जथा साध्याद्वमिङ् वहिमहि ची प्लस यक् प्लस त सार्वधातुके यक्। इदानीम् अत्र पश्यतु, तिप्तश्चि इति अस्ति। एतत्तु आत्मनेपदिनः चीयते इति, आत्मनेपदिनः कर्मणि। अनन्तरम् अत्र ता आतां ज इति भवति। इदानीम् अत्र ता इति अस्ति, परन्तु मध्ये चीयते इति यकारः आगच्छति खलु? तत् यकारः केन सूत्रेण आगच्छति? सार्वधातुके यक् इति सूत्रेण ककारः अलन्त्यं तस्य लोपः इत्यनेन इत् भवति। यकारः एव तिष्ठति, अतः छि योगः या इति भवति। इदानीं तकारः एव खलु, परन्तु अत्र किमर्थम् अत्र ते इति भवति चीयते? अत्र अन्य सूत्रम् आगत्य कार्यं करोति। एतत् आरम्भ बाल्यकाले वयं सर्वे क्रीडितवन्तः। तत् समये किञ्चित् हैड् अण्ड् सीक् इति अस्ति खलु? कुत्रापि एतत् भवति एव। तदेव अत्र ता इति अस्ति। किमर्थम् अत्र ते इति भवति? इदानीं क्रीडा आरम्भं करोति। अत्र स्थित आत्मनेपदानां टेरे इति अस्ति। तित् आत्मनेपदानां तित् भवति। अत्र तकार उत्तरवर्ती अकारः अस्ति, अकारस्य स्थाने एकारः भवति, अतः ते इति भवति। केन सूत्रेण? तिते आत्मनेपदानां टेरे। इदानीम् अत्र
ची रस्वमेव भवति, यक्ल यक् अनन्तरं ते इति भवति, चीयते हम्म। एव। परन्तु ची। अत्र ची इति दीर्घं भवति। सुशीला हम्म। भगिनी, आम् आम् ऐ अण्डर्स्टाण्ड्। ची इति दीर्घं भवति। आम् केन सूत्रेण दीर्घं भवति? अकृत् सार्व धातुक अकृत् सार्वधातुकयोर् दीर्घः कृदन्तमस्ति खलु अत्र। एतत् अत्र सर्वाणि पदानि कृदन्तमस्ति। कृदन्तमस्ति। अकृत् सार्वधातुके इदानीम् अत्र आत्मनेपदिनः भवति। आकृत् कर्मणि अस्ति, आकृत् सार्वधातुके इत्यनेन दीर्घः भवति। अतः एव अत्र चीयते इति भवति। अनन्तरं किं प्रश्नः इदानीं? तावदेव खलु? तावदेव तावदेव। तावदेव। इक रस्व इकारस्य स्थाने दीर्घं भूत्वा चीयते चीयते इति भवति। चीयते इति भवति। अग्रे पठतु वीणा भगिनी। Chitti is this one. Which one should I read? चिति चीयते। इदानीं चिञ्ज् भवती एव पठितवती खलु? No, Chin, Sushila Mahodaya, right? Chitti is the next one. पठतु। Chitti, Chint, to remember. Chintayati, Chintyate, Chintishyati, Chintayishyati, Chintayishyati, Chintayitavyam, Chintaniyam, Chintitaha, Chintita, Chintitam, Chintitavan, Chintitavati, Chintayan, Chintayanti, Chintayamanaha, Chintayitva, Vichintya, Chintayitum. Chintayati is Latlakara, Chintyate is Karmani, Chintayishyati Litlakara, Chintayitavyam is Tavyat, Chintaniyam is Aniyar, Chintitaha, Chintita, Chintitam is Itta Pratyaya, Pullinga, Strilinga, Napumsakalinga. इक्तवा Ta Pratyaya. Chintitavan is Tavatu Pratyaya. Chintitavati is Strilinga. Chintayanti is Shatru, Pullinga, Strilinga. Chintayamanaha is Shanach. Chintayitva, Tva Pratyaya, and Vichintya is Labantam. Chintayitum is Tumun Pratyaya. प्रश्नः उदेति वा? No. इदानीं एकनिमिषं महोदय। अन्ये Echo is coming. एकनिमिषं महोदय। I don't know how to. सुशीला भगिनी भग्नं करोतु, अनन्तरम् आगच्छतु। प्रश्नः उदेति वा अत्र किमपि? न महोदय। सुशीला भगिनी, सुशीला भगिनी अस्ति वा? वीणा भगिनी एव पठतु अग्रे। Okay, Chidir. No, I am all right. There is no questions, Modi. Okay. अस्तु। Sushila Bhagini, you can read. Chidir. चिदिर् इति अस्ति। अत्र पूर्वं मया प्रेषितं वर्ग आरम्भसमये। चिदिर् इति इर् इत् संज्ञा वाच्या इति मया प्रेषितं। पुष्पा दीक्षित महोदयस्य पुस्तकं, महोदयायाः पुस्तकं मम समीपे अस्ति।
तत्र एव मया स्वीकृतं फोटो अत्र स्वीकृत्य मया प्रेषितमेव अत्र वार्तिकम् अस्ति अतः चिदिर् बिदिर् इति अस्ति चेत् तत्र इर् इत् भवति इदानीम् अग्रे पठतु सुशीला भगिनी Chidar, to cut into pieces. Chinatti, chidyate, chetsyati. Chetavyam, chedhaniyam, chinnaha, chinna, chinnam, chinnavan, chinnavati, chindan, chindanti, chitva, vichidya, chetum. Chinati, लट्लकार कर्तरी छिद्यते कर्मणि चेत्स्यति लृट्लकार चेतव्यम अनीयत तव्यत छेदनीयम अनीयत छिन्नः छिन्ना छिन्नम उक्त प्रत्यय पुल्लिंग स्त्रीलिंग नपुंसकलिंग चिन्वान चिन्नवान चिन्नवती तवतु प्रत्यय छिन्दन छिन्दन्ति शत्रु प्रत्यय चित्वा त्वान्तं विच्छिद्य ल्यबन्धं छेतुं तुमुणान्तम् अत्र प्रहेलिका अस्ति वीणा भगिनी पठतु प्रहेलिका राजन् कमलपत्राक्ष तत्ते भवतु चाक्षयम् आसादयति यद्रूपं करेणुः करणैः विना अत्र पठतु अर्थं पठतु lotus eyed king, may you have in plenty of that form of karenu, she elephant, without karanas, sense organs. That is the meaning. Answer, from the word karenu, if the consonants like k, r, n are removed, the form that remains is a adhikam a adhikam uhu. That is, a plus a gives I plus uhu gives ayuhu. So the verse means, may you live long, O king. अत्र प्रहेलिका अत्र किम् अस्ति उल्लेखः किं भवति इति राजन् इति किं पदं राजन् नकारान्त पुल्लिंग एकवचनं किम् एकवचनं सम्बोधने एकवचनं राजन् अनन्तरम् अत्र कमलपत्राक्ष एतदपि सम्बोधनम् अकारान्तः पुल्लिङ्गः कमलपत्राक्ष इति शब्दः अस्तु अनन्तरं तत् किम् अस्ति तत्ते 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 भवतु तत् प्रथम एकवचनम् एतत् शब्द ते बहुवचनं सह शब्द अत्र भवतु लोट्लकार भूसतायां तदेव वक्तव्यं भूसतायां इति धातोः भवतु लोट् लकारः प्रथमपुरुषे एकवचनम् एतदेव प्रश्नः उदेति अत्र भवतु लिखतु अङ्कः तु द्वयम् अस्ति 2 marks questions भवतु लिखतु अत्र भूसतायाम् इति धातोः भवतु प्रथमपुरुष लोट् लकारे एकवचनं तदेव अत्र लेखनीयम् अनन्तरमेव mark 2 will be coming to you otherwise it will not come अस्तु अनन्तरम् अत्र भवतु अनन्तरं अक्षयं किम् अभवत् अत्र सन्धि सवर्णदीर्घ सूत्रं सवर्णदीर्घ अकः सवर्णे दीर्घ अकः सवर्णे दीर्घः इति अस्ति अक्षयम् इत्युक्ते किम् अक्षयं अक्षयम् अक्षयम् is to prosper
Iksha is ice. अक्षयम् इत्युक्ते न क्षयति. Okay, plenty. क्षयम् इत्युक्ते क्षयरोगः. To reduce. शरीरे क्षीयते इति शरीरं. क्षीयते इति शरीरम्. आरम्भकालं वयं बहु उन्नतरूपेण आसीत्. इदानीं कालः गच्छतः अतः क्षयः भवति. अत्र मुखं समीचीनतया नास्ति, हस्तमपि समीचीनतया नास्ति, पादम् एकं कोणे भवति, हस्तम् एककोणे भवति, तदेव भवति किञ्चित् कालानन्तरम्. अतः एव क्षीयते इति शरीरं नश्यति इति खलु. किञ्चित् कालानन्तरं क्रमेण शनैः नश्यति, क्षयति भवति, क्षयं भवति. क्षयम् अनन्तरम् आसादयति. उपसर्गपूर्वकः सद् धातोः आसादयति इति निजन्तमस्ति. अनन्तरं किमस्ति? यद् रूपं. यद् रूपम्. अत्र किमपि नास्ति एव, वर्णमेलनमेव. यद् रूपम्. अनन्तरं करेणुः. करेणुः इति प्रथमपुरुषे एकवचनमेव. अनन्तरम् अत्र करणैः नपुंसकलिङ्गं. करणम् इति नपुंसकलिङ्गं. करणैः इति तृतीया बहुवचनं. तृतीया विभक्ति बहुवचनम् अस्तु. अनन्तरम् अत्र विना इति अव्ययपदमस्ति. अत्र विना कुत्र कुत्र भवति? विना इति पदं संस्कृते त्रीणि स्थानानि स्वीकृत्य आगच्छति. कुत्र भवति चेत् अत्र तृतीया पञ्चमी, द्वितीया तृतीया पञ्चमी इति स्थाने आगच्छति. 2, 3, 5 लिखतु कुत्रापि. तत् स्थाने एव अत्र विना प्रयोगं कुर्मः. अत्र करणैः इति अस्ति खलु तृतीया, अतः विना इति भवति. अनन्तरं द्वितीया अपि भवति. द्वितीयस्थाने अपि विना भवति. द्वितीयस्थाने भवति, तृतीयस्थाने भवति, अनन्तरं पञ्चमस्थाने अपि विना भवति. कुत्रापि एतत् आगच्छति चेत् वयं द्रष्टुं शक्यते एव. अस्तु, इदानीम् अत्र इदानीं करण इति अस्ति चेत् इक् प्लस् रेपः प्लस् न. इदानीम् अत्र आ प्लस् ए प्लस् अत्र करणुः आ प्लस् रे अकारः एकारः ऊः करणुः इति अस्ति. इदानीम् अकार एकार मेलनेन किं भवति? ऐकारः भवति. ऐकारः ऊः भवति आयुः. किमर्थम् अत्र ऐकारः आ इति भवति? वृद्धिसन्धिया माया पूर्वम् उक्तम् अत्र. एचो यवा यावः. अयादेशः एकारस्य स्थाने, ऐकारस्य स्थाने आयादेशः भवति. यान्तवान्तादेशसन्धि. एचो यवा यावः इति यान्तवान्तादेशसन्धिः भवति. अतः अत्र आयुः इति भवति. अदनाल मे Raja is getting blessed, blessings from somebody. May you live long, O king. इति अस्ति. अग्रे अत्र सुभाषितं चत्वारः भवति. अग्रिमवर्गे पश्येम. मङ्गलश्लोकं वदतु. सुशीला भगिनी वदतु मङ्गलश्लोकम्.
आम् महोदय, आम् महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम। अग्रिम शुक्रवासरे वर्गः अस्ति एव। ओके। सर्वेभ्यः नमस्कारः, धन्यवादः। धन्यवादः। अस्तु।